उद्घाट्य योगकलया हृदयाब्जकोशं धन्यैश्चिरादपि यथा रुचिगृह्यमाणः यः प्रस्फुरत्यविरतं परिपूर्णरूपः श्रेयस्समे दिशतु शाश्वतिकं मुकुन्दः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमस्सभायै साध्यक्षायै विश्ववैदिकविज्ञान सम्मेलनस्य अस्य सत्रस्य सन्माननीयाः अध्यक्षाः ब्रह्मश्रिया विराजिताः कृष्णन् महोदयाः तान् प्रणतिपुरस्सरम् अभिवन्द्य उपमञ्चं विराजमानेभ्यः मद्गुरुवर्येभ्यः राणी सदाशिवमूर्तिमहाभागेभ्यः च प्रणतिपुरस्सरं नमस्कारान् समर्प्य उपस्थितान् सर्वान् च अभिवन्द्य अविलम्बं मदीयान् विचारान् अत्र प्रस्तौमि। वस्तुतः भारतीय मनोविज्ञाने नैके विषयाः तादृशाः सन्ति येषां वैशिष्ट्यं वैलक्षण्यञ्च पाश्चात्य मनोविज्ञानतः पृथक्तया स्वयं सिद्धं वर्तते। तेषां सर्वेषामपि विषयाणाम् आलोडनम् अथवा अवलोकनम् अत्र प्रदत्ते समये भवितुं नार्हति। अतः एकं विषयमादाय तत्र मदीय पत्रप्रस्तुतिं करिष्यामि। भारतीय मनोविज्ञाने मनस्सङ्कल्पना इति। प्लीज़ नेक्स्ट स्लाइड। सामान्यतया वयं सर्वेपि जानीमः किं मनः नाम इति चेत् मन्यते अनेन इति मनः यदतीन्द्रियमिति अस्माभिः स्वीक्रियते, कैश्चिच्च इन्द्रियत्वेनापि स्वीक्रियते। ज्ञानविज्ञानस्य निर्देशकं भवति मनः। विश्वस्य सर्वज्ञानस्य आश्रयस्थानमस्ति। सर्वेषु इन्द्रियेषु प्रधानत्वेनापि स्वीक्रियते इदं मनः। एतादृशस्य मनसः यद् स्वरूपं भारतीयैः प्राच्यविद्यायां चिन्तितम् उपस्थापितञ्च तत् कथम् अस्माकं वैशिष्ट्यं वैलक्षण्यं च प्रतिपादयति इति प्रमुखः विषयः अद्यतन मम पत्रस्य। नेक्स्ट प्लीज। तदादौ वयं किञ्चित् सिंहावलोकनं कुर्मः। यत् पाश्चात्यमनोविज्ञानस्य यदा आविर्भावः अभवत् तदनन्तरं तैः स्वकीयविचाराः कथं प्रस्तुताः, तेभ्यश्च किं वैशिष्ट्यम् अत्र भारतीयमनोविज्ञाने अस्माभिः लक्षयितुं शक्यते इति। यद्यपि मनोविज्ञानस्य आविर्भावविकासादिविषयेषु पाश्चात्यानां योगदानं महनीयं वर्तते, तद्वदेव भारतीयदर्शनशास्त्रेषु वेदेषु उपनिषत्सु च मनोविज्ञानस्य सत्ता या उपलभ्यते सापि तथैव अस्माकं कृते महत्तरा। आत्मनः मनसः चैतन्यस्य च विज्ञानं मनोविज्ञानमिति समस्यान्तरे यथा यथा परिभाषा परिवर्तिता तदनुसारमपि प्राच्यदर्शनशास्त्रं निरीक्षितुं शक्यते। तदादौ पाश्चात्यानां प्रीवियस् स्लैड् प्लीस्। पाश्चात्यानां या संकल्पना वर्तते शास्त्रस्य अस्य विषये सा ईषदत्र प्रस्तूयते। अकॉर्डिंग टू वेस्टर्न साइकोलॉजी, कॉन्सेप्ट ऑफ साइकोलॉजी, तत्र कस्यचित् प्रसिद्धस्य मनोविज्ञानिनः वाक्यं मया अत्र प्रस्तूयते। मैकडोगल ब्रवीति यत् psychology may be best and most comprehensively defined as the positive science of the conduct of living creatures इति एका सामान्य परिभाषा अथवा सारांशतया तैः मनोविज्ञानस्य इत्थं प्रकारेण स्वरूपं निर्दिश्यते। साम्प्रतिके काले साइकोलॉजी इट इज टेकन एज द स्टडी ऑफ ह्यूमन बिहेवियर। नेक्स्ट स्लाइड प्लीज। सामान्यतया यदि एतस्य शास्त्रस्य स्वतन्त्ररूपेण यः आविर्भावः पाश्चात्यदेशेषु जातः सः लक्ष्यते चेत् नाति दीर्घकालः तस्य सञ्जातः। सो वी कैन फाइंड द डेवलपमेंट ऑफ इंडिपेंडेंट स्टडी ऑफ बिहेवियर एज अ साइकोलॉजी इन द 18th और 19th सेंचुरी इट्सेल्फ। यतोहि आदौ विषयोऽयं दर्शनशास्त्रेषु अन्तर्हितः आसीत्। तदुत्तरकाले यूरोप देशेषु जर्मन देशेषु च अस्य विषयस्य स्वतंत्र अध्ययन विषयत्वेन यदा स्वीकारः अभवत् तदा 18th शताब्दौ एतस्य स्वतंत्रतया सत्ता स्वीकृता। सो वी कैन कंसिडर दैट दिस साइकोलॉजी हैज इंडिपेंडेंटली स्टार्टेड इट्स डेवलपमेंट इन द 18th सेंचुरी ऑनवर्ड्स। तर्हि तदनन्तरं शताब्दीद्वयम् अथवा शताब्दीत्रयं यः विकासप्रवासः परिलक्ष्यते तस्मिन् नैकानि परिवर्तनानि अस्माभिः अवलोक्यन्ते। अर्थात यदा अस्य विषयस्य पाश्चात्य देशे प्रवासः आरब्धः तस्मिन् काले सर्वप्रथमम् इट वाज कंसिडर्ड एज द
स्टडी ऑफ सोल इति। कालांतरे पुनः विज्ञानादि क्षेत्रेषु विषयस्यास्य सिद्धान्तस्यास्य तथा प्रयोगपुरस्सरम् अनुशीलनं कर्तुं न शक्यते इति कृत्वा इदं सिद्धान्तम् अथवा अमुं विषयं विहाय पुनः मनः इति स्वीकृत्य तैः चर्चा कृता यत् मनोविज्ञानं नाम मनसः अध्ययनं करोति इति। पुनः कालान्तरे स एव प्रश्नः आगतः यत् मनसः प्रयोगपुरस्सरं वैज्ञानिकम् अध्ययनं प्रयोगपुरस्सरम् अनुशीलं वा कथं विधातुं शक्यते इति हेतोः कालान्तरे 19 शताब्दौ केचन विज्ञानिनः मनोविज्ञानिनः सन्ति ये अमुं विषयं स्वीकृत्य आगताः यत् इट इज कंसिडर्ड एज द स्टडी ऑफ कॉन्शियसनेस। यत् किंचित् वा अस्माभिः द्रष्टुं शक्यते, ऑब्जर्व कर्तुं शक्यते, यस्य उपरि किंचित् अध्ययनं वा कर्तुं शक्यते। कालान्तरे च पुनः अपडेटेड वर्जन आगतं 20 शताब्दौ अमेरिकायां जेबी वैट्सन तादृशाः नैके मनोविज्ञानिनः आसन् ये एतस्य शास्त्रस्य प्रमुखम् अध्ययनस्य विषयं बिहेवियर व्यवहारः इति उक्तवन्तः। तर्हि यः विकासक्रमः अथवा ये तावन्ताः प्रमेयविषयाः तत्र परिवर्तनशीलाः दृष्टाः तद्दृष्ट्वा तेष्वेव विद्यमानः एकः विलियम वुडवर्थ इति मनोविज्ञानी वर्तते। सः परिहासदृष्ट्या उपहासात्मकदृष्ट्या एवं व्याख्याति मनोविज्ञानस्वरूपं यत् फर्स्ट साइकोलॉजी लॉस्ट इट्स सोल, देन इट्स माइंड, देन इट लॉस्ट इट्स कॉन्शियसनेस, it still has behavior of a sort। अर्थात कः अस्य प्रमेय विषयः स्यात् येन वयं तार्किकम् अध्ययनं कर्तुं शक्नुमः इत्यत्र यद् वैमत्यं तत्र बहुधा परिलक्ष्यते तदनुसारं काले काले तेषां प्रमेयसिद्धान्ताः परिवर्तिताः, तदनुगुणं च व्याख्याः परिवर्तिताः, तदनुगुणं च तेषां मनसः स्वरूपविषये यत्किञ्चित् चिन्तनमस्ति तदपि अस्माभिः परिवर्तितमस्ति इति द्रष्टुं शक्यते। तर्हि एतैः परिवर्तनैः प्रामुख्येन यद् निष्कर्षरूपेण उपस्थापितं मनसः स्वरूपं यत् पाश्चात्यमनोविज्ञाने वर्तते तच्च ह्यूमन साइके और माइंड इज इन डिवाइडेड इनटू 2 डिफरेंट पार्ट्स, 3 लेयर्स एंड 3 कॉम्पोनेंट्स। एतद् सिग्मंड फ्राइड मतं वर्तते। तद् उत्तरवर्ती काले ये आगताः मनोविज्ञानिनः तेषु अस्य अधिकः प्रभावः आसीत् इति हेतोः प्रायशः मनसः स्वरूपम् इत्थं रूपेण सर्वत्रापि अस्माभिः व्याख्यातमस्ति इति द्रष्टुं शक्यते। साम्प्रतं वयं चिन्तयामः किमिदं स्वरूपं तथा सामग्र्यान् अथवा समग्रतया सर्वान् विषयान् विशदीकरोति वा इति चेत् न। अतः तदत् विषये ज्ञातुम् अस्माभिः भारतीय संकल्पनाः याः सन्ति ताः किञ्चित् अवलोकनीयाः इति। नेक्स्ट स्लाइड प्लीज। तर्हि अस्माभिः यद् उक्तं पाश्चात्यदर्शने प्राचीनपाश्चात्यमनोविज्ञानेपि आत्मनः मनसः चैतन्यस्य या चर्चा विहिता अस्ति तद्वत् वेदेषु उपनिषत्सु दर्शनशास्त्रेषु च आत्मानं मनः चैतन्यम् एतत् सर्वम् अधिकृत्य या चर्चा विहिता तदादाय इत्थं वक्तुं शक्यते यत् बहु विशदतया सामग्रिकम् एकं होलिस्टिक् अप्रोच ऑफ माइंड यद् अस्माभिः प्रस्तूयते तद् वस्तुतः इतोपि वैलक्षण्यं वैशिष्ट्यं च धारयति। किम् अस्ति तत् स्वरूपमिति चेत् तत्र I have quoted few references from Vedas, Upanishads, Bhagavad Gita and all. I will not read out all of them, but तत्र अष्टचक्र नवद्वारा देवानां पूरयोध्या आत्मावारे दर्शनेन श्रवणेन मत्या विज्ञानेन सर्वं विज्ञानं भवति। Yes sir. जगज्जितं केन मनोहियेन। इट मे बी लाइक अ क्वेश्चन, केन जितं चेत येन मनोहितम, अर्थात वन हु हैज द माइंड पावर is able to win the world, like that. So many quotations are there which are reflecting the holistic approach of mind in our Bharatiya Manovijnana. Next please. एतत् सर्वमपि बहुधा अहं न विशदीकरोमि यतोहि आचार्याणां भाषणे तैः अयं श्लोकः पूर्वम् उद्धृतः एव आकारैः इंगितैः गत्या चेष्टया इत्यादि। अर्थात अंतर्गतं मनः अपि ज्ञातुम् एवम् अंतर्गतं मनः गृहीतुम् अथवा ज्ञातुं
अस्माकं कृते कानि कानि साधनानि उपलभ्यन्ते इति चेत् तत्र आकारः वर्तते। तस्य व्यक्तित्वलक्षणे अपि वयं वदामः पञ्चभिर्वकारैः वस्त्रेण वपुषा वाचा विद्यया विनयेन च पञ्चभिः वकारैः व्यक्तित्वम् अस्माभिः ज्ञातुं शक्यते। तथैव मनुस्मृतौ इत्थमपि उक्तम् आकारेण इङ्गितेन गत्या चेष्टया भाषितेन नेत्रवक्त्रविकारैश्च गुह्यते अन्तर्गतं मनः। तर्हि एतत् सर्वमपि रिफ्लेक्ट् करोति कुत्र इति चेत् 20शताब्दौ JB वाट्सन् महोदयः यदा आगत्य वदति यत् मनोविज्ञानं नाम आत्मनः मनसः चैतन्यस्य वा अध्ययनविषयः नास्ति अपितु व्यवहारस्य अध्ययनविषयः चेत् एतदेव मनुस्मृतौ अस्माभिः द्रष्टुं शक्यते यत् व्यवहारः अपि कैः साधनैः ज्ञातुं शक्यते इति चेत् आकारः इङ्गितम् इत्यादि। अर्थात् ऑल दीज आर द हेल्पफुल थिंग्स टू स्टडी द बिहेवियर। अतः अंतर्गतं मनः यदा बाह्यरूपेण अस्माभिः ज्ञातव्यः इति अस्ति चेत् ज्ञातव्यम् इति अस्ति चेत् तर्हि एतानि साधनानि अस्माकं कृते उपयुक्तानि भवन्ति। नेक्स्ट, तर्हि अन्ततो गत्वा सामान्यः प्रश्नः नाम का आवश्यकता भवति मनोविज्ञानस्य इति चेत् तत्र पाश्चात्याः नैकविधान् विचारान् प्रस्तुवन्ति। अस्माकं तु संकल्पना स्पष्टा अस्ति यत् मनसः दूषणं दूरीकर्तुं तथा मनसः शुद्धिकरणाय याः मनसः वृत्तयः सन्ति ताः अपसारयित्वा बन्धनात् मुक्तिं प्राप्तुं मानसिककर्मणः शुद्धिकरणाय एतत् प्रमुखम् उद्दिष्टमस्ति अस्माकं भारतीय संकल्पनायां मनोविज्ञानस्य। मनः शुद्धिकरणाय मनसः शुद्धिकरणाय याः वृत्तयः सन्ति ताः अपसारयित्वा मुक्तिप्राप्तये अपि च यदि केचन दोषाः मानसिकदोषाः मानसिकपतयः सन्ति तासां दूरीकरणाय। अतः इमानि उद्दिष्टानि मनसि निधाय अस्माकं संकल्पनाः प्रवर्तिताः। तस्मात् मनसः यत् स्वरूपं मया आदौ तत्र पाश्चात्यदृशा प्रदर्शितं तदपेक्षया वैशिष्ट्यपूर्णं स्वरूपमस्ति। यतोहि स्वरूपादेव उद्दिष्टप्राप्तिः अस्माभिः कर्तुं शक्यते अग्रे। तर्हि कुत्र कुत्र तत् सर्वं सन्दर्भादिकमत्र मनोब्रह्म मनो वै प्रजापतिः मनसि हि अयमात्मा प्रतिष्ठितः कामसङ्कल्पो विचिकित्सा। अर्थात् एतत् स्वरूपं प्रदर्शयितुं किं तात्पर्यमिति चेत् या संकल्पना पाश्चात्यैः मनसः विषये स्वीक्रियते सा मर्यादिता वर्तते, किन्तु तस्मिन्नेव स्थने अस्माभिः तद् एतावद् व्यापकं कृतमस्ति यत् तद्वारा वयं ब्रह्मतत्त्वं प्रति अपि तस्य निर्देशं कुर्मः। मनो ब्रह्म इति मनो वै प्रजापतिः इति। अर्थात् केवलं इट्स नॉट लिमिटेड अप टू द इंटरनल और आउटर एक्सटर्नल बिहेवियर ऑफ अ पर्टिकुलर ह्यूमन बीइंग बट वी आर टेकिंग इट अप टू द मार्ग। कुत्र पर्यन्तं सः मार्गः गच्छति? सः ब्रह्म प्राप्ति पर्यन्तं मार्गः गच्छति। अतः वी आर कंसिडरिंग इट एज द प्रजापतिः ब्रह्म। एतावत् तस्य उदात्तं स्वरूपम् अस्माभिः विशदीक्रियते, तेन तस्य सूक्ष्मेक्षिकया अध्ययनम् अस्माभिः विधेयम् इति तात्पर्यम् अवगम्यते। नेक्स्ट प्लीज। परवर्तिनी काले अस्माकं दर्शनेन प्रभाविताः नैके मनोविज्ञानिनः सन्ति। वन ऑफ देम इज कार्ल यूंग हू वाज मच इन्फ्लुएंस्ड बाय द इंडियन फिलोसफी। तेन टॉपोलॉजी ऑफ माइंड इति यत् किञ्चित् तत्र प्रकाशितम् आसीत् तस्य अथवा अल्फ्रेड एडलर हू डिलिवर्ड द कॉन्सेप्ट ऑफ इंडिविजुअल साइकोलॉजी। एते सर्वेपि ऊनविंशशताब्दस्य उत्तरवर्ती काले यदा आगताः तदा भारतीय तत्त्वज्ञानस्य अध्ययनेन तत् प्रभावेन प्रभाविताः यत्किञ्चित् सिद्धान्तं प्रतिपादितवन्तः तस्य सर्वस्यापि सिद्धान्तस्य मूलम् अस्माभिः एतत् द्रष्टुं शक्यते। एवं प्रकारेण मनसः स्वरूपम् अस्माकम् उपनिषत्सु व्याख्यातं वर्तते, वेदेषु व्याख्यातं वर्तते। तत्र अथर्ववेदः वदति मनसे चेतसे धिये आकुतये उत चित्तये मत्यै श्रुताय चक्षसे विधेम हविषा वचम वयम इति। अर्थात मनसे इत्यनेन संवेदनाः प्रेरणाः इमोशंस एंड मोटिवेशंस आर कंसिडर्ड। धिये अवधानं स्मृतिः बुद्धिः इति। चित्तये इत्यनेन स्मरणं विस्मरणं। श्रुताय इत्यनेन श्रवणं। चेतसे इत्यनेन चेतना चिन्तनं। मत्यै आकूतये। एतानि सर्वाणि अपि तत्त्वानि अस्माकं कृते मनसः यत् विशदं स्वरूपमस्ति तस्य यद् वैशिष्ट्यम् अस्माभिः स्वीक्रियते तत् प्रतिदर्शयन्ति। एवमेव उपनिषत्सु अपि
एते विचाराः अथवा विशिष्य मनसः स्वरूपं यदस्ति तत् कथं रूपेण प्रतिपादितम् इति द्रष्टुं शक्यते। अस्य प्रभावः परवर्तिनि काले अन्येषु अपि पौराणिकग्रन्थेषु महाभारते वा गीतायां वा अस्माभिः लक्षयितुं शक्यते। आत्मानं रथिनं विद्धि, शरीरं रथमेव तु, बुद्धिं तु सारथिं विद्धि, मनः प्रग्रहमेव च, इन्द्रियाणि हयान्याहुः, इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः, यो बुद्धेः परतस्तु सः। एतस्यैव प्रभावः तत्र गीतायामपि अस्माभिः लक्षीक्रियते। नेक्स्ट प्लीज। एतावत् पर्यन्तम् उपनिषत्सु अथवा वेदेषु ये विचाराः मनसः स्वरूपं प्रकटयन्ति, विशदीकुर्वन्ति, तदादाय एव अग्रिमे काले परवर्तिनि काले यत्किञ्चित् साहित्यं सृष्टं तत्रापि लक्षयितुं शक्यते। भूमिरापनलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्नाः प्रकृतिरष्टधा इति भगवद्गीतायामपि प्रोक्तं वर्तते। यच्च कठोपनिषद्वाक्यं पूर्वम् अत्र मया वाचितं तस्यैव भगवद्गीतायां प्रभावः। इन्द्रियाणि पराण्याहुः, इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः, यो बुद्धेः परतस्तु सः। अर्थात् एतत् सर्वमपि मनसः स्वरूपं विशदीकृत्य अस्मान् बोधयति यत् तस्य नियोगः, तस्य नियन्त्रणं, तस्य उपयोगः कथं कर्तुं शक्यते इति। वी आर नॉट टेलिंग ओनली अबाउट द स्ट्रक्चर ऑफ साइके और स्ट्रक्चर ऑफ माइंड, बट instead of that we are explaining how to control it, how to manage that. असंशयं महाबाहो मनो दुर्निग्रहं चलं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं। किन्तु अनन्तरम् अग्रिमे काले योगशास्त्रवत् तत्रापि उक्तम् अभ्यासवैराग्याभ्यां तस्य निग्रहः कर्तुं शक्यते। तर्हि स्वरूपमात्रकथनेन वयं न तृप्ताः, अपि तु तस्य परिष्कारः, तस्य चिकित्सा, तस्य नियन्त्रण उपायाः च अस्माभिः तत्र विशदीकृताः इति वैशिष्ट्यमस्ति अस्माकं तदपेक्षा इति सारः। अग्रे चरकसंहितायाः अपि उद्धरणानि आचार्यैः प्रदत्तानि। तत्र द्वित्राणि उद्धरणानि मयापि अत्र स्वीक्रियन्ते। यत् अतीन्द्रियं पुनर्मनः सत्त्वसंज्ञकं चेति इत्याहुः। अर्थात् मनसः सम्पर्केण एव इन्द्रियाणि तेषां विषयग्रहणं कर्तुं समर्थाः भवन्ति। तर्हि प्रथमं स्वरूपं, तदनन्तरं तस्य नियन्त्रण उपायाः, तदनन्तरं तस्य प्रोसेस् अर्थात् प्रक्रिया विषये अपि अस्माभिः विशदीक्रियते। अर्थात् विषयग्रहणं कर्तुं कदा समर्थाः भवन्ति इति चेत् मनसः सम्पर्केण एव। अतः मनः पुरस्साराणि इन्द्रियाणि अर्थग्रहणसमर्थानि भवन्ति। तत्र यदि सन्तुलनं यदि अस्माभिः योग्यतया न विधीयते चेत् का हानिः इति चेत् मानसिकरोगाणाम् उत्पत्तौ तदेव मुख्यं कारणमिति अस्माकं चरकसंहिता। मनसस्तु चिन्त्यमर्थः, तत्र मनसे बुद्धेश्च ते एव समानतिहिन मिथ्यायोगाः प्रकृतिविकृतिहेतवो भवन्ति। अर्थात् मनसः सम्पर्कः विषयग्रहणार्थं यदा इन्द्रियेण सह भवति तत्र यत् सन्तुलनम् अपेक्षते तत् यदि योग्यतया न जायते चेत् मनोविकाराः उत्पद्यन्ते। अतः हाउ टू प्रिवेंट दैट मनोविकारास् इत्ययं विषयः अपि अत्र अस्माभिः स्वरूपेण सह, नियन्त्रणेन सह, प्रक्रियायामपि अवगन्तुं शक्यते इति आशयः। नेक्स्ट प्लीज। सुश्रुतसंहितायां तु यथा त्रैगुण्य विवरणं कृतं वर्तते, सात्विकं मनः, राजसिकं मनः, तामसिकं मनः, तत्र तेषां स्वरूपवर्णनं विधाय इदमपि उक्तं वर्तते यत् तामसास्तु विशदित्वम्। अर्थात् तामसिकमनसा एव सर्वेपि विकाराः, मनोविकाराः उत्पद्यन्ते। अतः तेषु के दोषाः द्रष्टुं शक्यन्ते इति चेत् बुद्धेः निरोधः, ज्ञानं दुर्मेधस्त्वम्, अकर्मशीलता, निद्रालुत्वं। तर्हि एकैकः अपि अंशः एवं लक्ष्यते चेत् स्वरूपमात्र वर्णनं नास्ति, अपि तु स्वरूपं, तदनन्तरं तस्य नियन्त्रणं, तदनन्तरं मनसः नियन्त्रणे यदि असन्तुलनं जायते चेत् किं भवितुमर्हति, तदनन्तरं च के मनोविकाराः उत्पद्यन्ते। यदि तादृशमनोविकाराः युष्मासु अपि संलक्ष्यन्ते चेत् तान् विकारान् दूरीकर्तुं किं करणीयमिति चेत् पुनः स्वरूपं विज्ञाय किं मनः भवत्सु योग्यतया अस्ति, यद् नास्ति तामसमनसः यदि गुणाः भवद्भिः अवगताः चेत् अवगन्तुं शक्यते। पर्टिक्युलर्ली दिस् टैप् ऑफ मनोविकार इज बीइंग caused because of this particular guna, तामस गुण। अतः तस्य दूरीकरणं करोमि चेत् ऑटोमेटिकली अस्माकं सः विकारः अपि अपगच्छति इति तात्पर्यम्।
एवं यथा वेद उपनिषद संहिता ग्रंथेषु उद्धरणानि स्वीकृतानि तथा दर्शनशास्त्रे तु महान् विचारः वर्तते। किं बहुना पूर्वं शास्त्रमिदं स्वतन्त्रतया न स्वीक्रियते स्म, इट् वास् टेकन् एस् द ब्रांच ऑफ फिलोसॉफी। अनन्तरकाले तत् स्वतन्त्ररूपेण शास्त्रमिति पाश्चात्यैः स्वीक्रियते, किन्तु भारतीय मनोविज्ञानस्य संकल्पना अद्यापि तथैव अस्ति यत् इट इज द ब्रांच ऑफ फिलोसॉफी, अर्थात मनोविज्ञानमिति स्वतन्त्र अध्ययनस्य विषयः नास्ति, स तु तत्त्वज्ञाने अन्तर्गतः एव एकः उपविषयः इति। नेक्स्ट, पातंजल योग सूत्रस्यापि अस्ति। नेक्स्ट, वेदांत दर्शनेषु आद्य शंकराचार्यस्य महत्वपूर्णं स्थानं विद्यते। तेषां विवेकचूडामणौ ग्रन्थे अंतःकरणचतुष्टय वर्णनं यद्वर्तते तद् अत्र उपस्थाप्य तदनुसारं कथम् अस्माकं मनोविकाराणाम् उत्पत्तिः अथवा कथं तस्य निग्रहः कर्तुं शक्यते इति नेक्स्ट स्लाइड मध्ये अस्ति। पश्यन्तु, माया एव मनोविकारस्य मूलमिति तत्र आशयः। राजस तामस गुणानां परिणामाः सन्ति मनोविकाराः। विवेकचूडामणौ तेषां वर्गीकरणम् एवं प्रकारेण विद्यते। कामः क्रोधो लोभः दम्भाद्यसूया इत्यादि वाक्यैः तत्र एकं लिस्ट अपि मया दर्शितम्। अर्थात् रजोगुण जनिताः ये मनोविकाराः सन्ति ते इत्थम् अत्र लक्षिताः। कामः, क्रोधः, लोभः, दम्भः, असूया, अहङ्कारः, ईर्ष्या, मत्सरः इति। तद्वत् नेक्स्ट स्लाइड मध्ये तामसगुणजनिताः ये मनोविकाराः सन्ति तेपि तत्र दर्शिताः सन्ति। अज्ञानम्, आलस्यं, जडता, निद्रा, प्रमादं, मूढता। अर्थात् एतेषां मनोविकाराणां मूलं यदस्ति तत् मनसः तामसिकत्वं वा राजसिकत्वं वा, तेषां ये गुणाः तत्र पूर्वं संहिताग्रन्थेषु वर्णिताः तद्वदत्र विवेकचूडामणौ अपि तामसिकगुणाः राजसिकगुणाः मनसः ये उक्ताः तदनुसारेण तत्र यः संतुलनस्य भावः वर्तते तत्र इतस्ततः यज्जायते तद्वारा तमोगुणजनितमनोविकाराः अथवा रजोगुणजनितविकाराः अस्माभिः द्रष्टुं शक्यन्ते। तर्हि एतावता बहुषु मन्त्रेषु अथवा सन्दर्भेषु मनसः यत् चिन्तनम् उक्तं तत्र आशयः एवं वर्तते यत् स्वरूपमात्रकथनेन वयं न तस्य मनसः विश्लेषणं कुर्मः, अपि तु तदग्रे स्वरूपं विज्ञाय स्वरूपस्य सूक्ष्मेक्षिकया अध्ययनेन मनोविकारपर्यन्तमपि गन्तुम् अस्माकं काचित् प्रक्रिया निर्दिष्टा अस्ति। सा च प्रक्रिया यदि तत्र थेरपी विषये अस्माभिः संलग्नीक्रियते चेत् इट कैन बी मोर एक्सप्लोर्ड बाय द वे ऑफ थेरपी। अतः स्वरूपमेव केवलं निर्दिष्टमस्ति भारतीय मनोविज्ञाने इति नास्ति इति मम कथनस्य आशयः। अतः उपर्युक्तेषु मन्त्रेषु मनसः क्रियमाणाः उल्लेखाः प्रायशो अर्वाचीन मनोवैज्ञानिकानाम् अभिमताः एव विद्यन्ते। यतोहि बहूनां तु मतानि अत्र प्रभावितानि अपि सन्ति भारतीय तत्त्वज्ञानात्। मनस्त्वत्र चैतन्यात्मकं वर्तितं, ज्योतिषां प्रकाशकानां श्रोत्रादिकानाम् एकमेव ज्योतिः प्रकाशितम् इति इत्यादि जाग्रद्दशायां यज्जाग्रतो दूरमुदैति इत्यादि वाक्यैः ज्ञायते एव। अतः एतावता भारतीय मनोविज्ञानस्य स्वरूपकथनावसरे सांख्य न्याय वेदांत बौद्ध मतानुसारी यत् स्वरूपमस्ति तद् यदि सूक्ष्मेक्षिकया अधीयते चेत् तदनुसारेण वयं वी कैन डायग्नोज द सिम्पटम्स, तद्वारा मनोविकारपर्यन्तं गन्तुं शक्नुमः। तेन च प्रक्रियायाम् आदाय अथवा प्रक्रिया माध्यमेन उपचारपद्धतिमपि स्वीयां विशिष्टां काचित् वयं निर्देष्टुं शक्नुमः। अतः स्वरूपस्यैव केवलम् अत्र विश्लेषणमस्ति इति न, अपि तु स्वरूपकथनेन सह नैके प्रक्रियाविषयाः अपि विचारिताः सन्ति, येषाम् अध्ययनेन we can introduce new therapies of counseling or maybe we can explore few new avenues in the field of therapy. एतस्य सर्वस्यापि अध्ययनेन इति मम अत्र कथनस्य सारः। भगवद्गीतायाः उद्धरणानि अपि मया उक्तानि एव। तर्हि एतावता भारतीय मनोविज्ञानस्य यत् चिन्तनं वर्तते, मनसः विषये या संकल्पना वर्तते, सा संकल्पना वेदादारभ्य संहिताग्रन्थेषु अथवा पौराणिकग्रन्थेषु अपि प्रतिफलिता दृश्यते। अतः तेषां सूक्ष्माध्ययनेन वयं स्वरूपादारभ्य प्रक्रियापर्यन्तं, प्रक्रियादारभ्य उपचारपद्धतिपर्यन्तमपि गन्तुं शक्नुमः। अतः तस्य अध्ययनेन we can introduce new therapy of counseling with the help of this concept of mind which is explained in the
our ancient text इति मम पत्रस्य सारः आसीत्। अत्र अवकाशं प्रदत्तवद्भ्यः सर्वेभ्यः अपि धन्यवादाः।